आदित्य हृदयम् श्लोकम् 1 ततो युद्ध परिश्रांतम् समरे चिंतया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् ततो युद्ध परिश्रांतम् समरे चिंतया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् ततो युद्ध परिश्रांतम् समरे चिंतया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् The great Rishi Agastya observed that Ramachandra Prabhu, the prince of Ayodhya, was exhausted in the battlefield, standing with great sorrow and deep thought to fight against Ravana, the king of Lanka, who was duly prepared for the battle.